मे वैवस्वन्मन्त्रे कलियुगे भवतारे जम्बोद्वीपे भावनवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्ण आ बाजुपर नमस्कारं చేస్తున్నాం पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः नरद्राय नमः पुरुषोत्तमाय नमः ग्रहाणानुकूल्यता शुभफला अवाप्ति मम सहकुटुम्बानां वर्तमान महादश अंतर्दश विदश सूक्ष्मदशा प्राणदशासु तत्तत्याभि वृद्ध्यर्थं मम सहकुटुम्बानां जन्मनक्षत्र जन्मराशि नामनक्षत्र नामराशि ముందుగా ఆడవలు బ్రేక్ చేయగలరేస్తుంది కేశవాయ నమః నారాయణాయ నమః माधवाय नमः माधवामहे कविङ्गवीनामवस्त्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाय शृण्वन्नोतिभिः श्रीवसादनो श्रीमहा मम धर्म विरोधेन नष्ट द्रव्य प्राप्यर्थं पुराणोक्त आयुर्युत पुत्र पौत्र अविच्छिन्न सत्संसार ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः ముందుగా మగవాళ్ళు ఆచరణ చేయండి. ఎడం చేతితో ఆ స్పూన్ పట్టుకొని గుడిలో నీళ్లు వేసుకోండి. ఆ వేసుకున్న తర్వాత ఆ ప్లేట్ లో వదిలేసి ముందుగా చేయగలుగుకోవాలి. నారాయణాయ స్వాహ మాధవాయ స్వాహ. చైత్రమాసే శుక్లపక్షే నవమ్యాం వాసరస్తు. सौम्यवासरे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुण विषयोद्भवस्य गीतालकानामधेयस्य कुमारस्य राघवद्विनामधेयस्य निखिलनामधेयस्य अस्य यजमानस्य सहस्य कोटिगोल्डगोत्रोद्भवस्य उत्तमनक्षत्रनामधेयस्य यजमानस्य धर्मपत्याः पुष्पलीलानामधेयस्य कुमारस्य द्वितीयश्रावदेयस्य भवज्ञानामधेयस्य अस्य यजमानस्य सहगुणं पार श्रीवान् पुत्रं विदर्भगोत्रोद्भवस्य मणिचैतन्यानामधेयस्य धर्मपत्याः श्वेतप्रियदक्षिणीनामधेयस्य माण्डविक कार्तिकनामधेयस्य अस्य यजमानस्य सहगुणं पार श्रीवान् पुत्रं गुडियं सुभाग्रावदेयस्य धर्मपत्याः त्रिपकपणावदेयस्य नागज्योतिरावदेयस्य सह गुणंबाण अक्षत्रपुष्पं देवकोटि श्रीवान् पुत्रं देयस्य देहश्रीनामदेयस्य
भव्यश्री नामधेयस्य अस्य यजमानस्य सह कुटुम्बानां गोत्रोद्भवस्य काशीमण्डल गोत्रोद्भवस्य जाडि वेंकटनारायण नामधेयस्य अस्य यजमानस्य धर्मपत्न्याः गीतामृतं नामधेयस्य कुमारस्य नामधेयस्य अस्य यजमानस्य सह कुटुम्बानां शुल्पिकोट गोत्रोद्भवस्य अंकम्म नामधेयस्य सुब्बाराव नामधेयस्य सह कुटुम्बानां अंदरू पलकंడి मम